నారాయణీయం 67வது దశకం రాసక్రీడై. पुरत्परानन्दरसात्मकेन त्वया समासादितभोगलीलाः असीममानन्दभरं प्रपन्नाः महान्तमापुर्मदमम्बुजाक्षः निलीयते सौ मयि मय्यमायं रमापतिर्विश्वमनोभिरामः इति स्म सर्वा कलिताभिमानाः निरीक्ष्य गोविन्दतिरोहितो भूः राधाभिधां तावदजातगर्वाम् अतिप्रियां गोपवधूं मुरारे भवानुपादाय गतो विदूरं तया सह स्वैरविहारकारी तिरोहिते तद्वै जाततापाः समं समेधा कमलाय दाक्षः वने वने त्वां परिमार्गयन्त्यः विषादमापुर्भगवन्नपारं हा चूट हा चम्पककर्णिकार हा मल्लिके मालतिबालवल्यः किं वीक्षितो नो हृदयैकचोरः इत्यादि तास्वत्प्रवणा विलेपुः निरीक्षितोऽयं सखि पङ्कजाक्षः पुरो ममेत्याकुलमालपन्ति त्वां भावना चक्षुषी वीक्ष्य काचित् तापं सखीनां द्विगुणी चकार त्वदात्मिकास्ता यमुनातटान्ते तवानुचक्रू किल चेष्टितानि विचित्य भूयोऽपि तथैव मानात् त्वया युयुक्तां ददृशुश्च राधां ततः समं ता विपिने समन्दात् तमोवतारावतिमार्गयन्त्यः पुनर्विमिश्रा यमुनातटान्ते वृषं विलेपुश्च जरुर्गुणांस्ते तथा व्यथासङ्कुलमानसानां व्रजाङ्गनानां करुणैकसिन्धो जगत्त्रयी मोहनात्मा त्वं प्रातुरासीरयि मन्दहासी सन्दिग्धसन्दर्शनमात्मकान्तं त्वां वीक्ष्य तन्व्य सहसा तदानीं किं न चक्रू प्रमदातिभारात् सत्वं गदात् पालय मारुते स। गुरुवायूरप्पा शरणं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।